तरौ सुनासौ सुखचित्तनो सुराराधितपादाब्जौ रमानारायणोस्तमः लसतु श्रीमदानन्दतीर्थेन्दुर्नो हृदम्बरे यद्वचश्चन्द्रिका स्वान्तसन्तापं विनिकृन्तति आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्री विश्वप्रसन्नतीर्थगुरुभ्यो नमः। प्रतिमासे पूर्णप्रज्ञ संशोधन मंदिर द्वारा तथा भारतीय दार्शनिक अनुसंधान परिषद इति संस्थया च अत्र तर्कताण्डवगोष्ठी समायोजयिष्यते। तत्र अस्मिन् सत्रे वेदापौरुषेत्वविचारः इति विषयमधिकृत्य संगोष्ठी प्रचलिष्यते। संगोष्ठ्याः अस्याः अध्यक्षरूपेण पदवीम् अलङ्कुर्वन्ति डॉक्टर नारायणाचार्यः, तथा विषयोपस्थापकरूपेण आचार्यः धनञ्जय आचार्यः अत्र वर्तते, तथा आचार्यः गुरुराज कल्कूराचार्यः अत्र वर्तते। तथैव अनेके विद्वांसः अत्र समुपस्थिताः। तेषां सर्वेषां स्वागतवचनैः स्वागतं कर्तुम् अत्र रङ्गनाथ कट्टी आचार्य महाभागाः समुपस्थिताः। तेषामपि स्वागतम्। आचार्यः इदानीं स्वागतवचनैः सर्वान् तोषयन्ति। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। अस्मद्गुरुसमारम्भां टीकाकृत्पादमध्यमां श्रीमदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। भारतीय दार्शनिक अनुसंधान परिषदा तथा पूर्णप्रज्ञ संशोधन मंदिरेण च आयोजिता गोष्ठीयम् इदानीम् आरभ्यते। अस्यां गोष्ठ्यां वेदापौरुषेयत्व विषये चर्चा विधीयते। अस्मिन् दिने द्वौ विद्वांसौ विषय प्रस्तुतिं कुरुतः। तत्र एकः डॉक्टर धनञ्जय आचार्यः, अपरः विद्वान् गुरुराज कल्कूर महाभागः। अस्याः गोष्ठ्याः अध्यक्षस्थानं निर्वहन्ति डॉक्टर नारायणाचार्यः। नारायणाचार्याः राष्ट्रीय संस्कृत विश्वविद्यालयस्य द्वैत वेदांत विभागे सह प्राध्यापकाः सन्ति। एते अन्यान्य गोष्ठीषु विद्वत्पूर्ण प्रबंध मंडनेन प्रथितचराः सन्ति। न केवलम् एतावत्, अन्यान्य पत्रिकासु विद्वत्पूर्ण लेखनेन च एते प्रथितचराः। अन्यान्य शास्त्रेषु कृत भूरि परिश्रमाः सर्वेषां चिरपरिचिताः। परमपूज्य श्रीपादानाम् अतीव प्रीतिपात्राश्च सन्ति। तेषाम् ICR पक्षतः युष्मत् पक्षतश्च हृत्पूर्वकं स्वागतं व्याहरामि। एवं अस्मिन् दिवसे डॉक्टर गुरुराज कल्कूर महाभागाः विषय प्रस्तुतिं कर्तुम् अस्माकं पुरतः उपस्थिताः सन्ति। एते पूर्णप्रज्ञ विद्यापीठे अध्यापकाः, अन्यान्य शास्त्रेषु कृत भूरि परिश्रमाः, विशेषतः मीमांसा शास्त्रे लब्ध प्रावीण्याः सन्ति। एतेषां पूर्णप्रज्ञ संशोधन मंदिर अपि च एते तेनाली परीक्षायां, मीमांसा विभागे तेनाली परीक्षायां उत्तम श्रेण्याम् उत्तीर्णाः सन्ति। सरलाश्च सन्ति। एतेषां पूर्णप्रज्ञ संशोधन मंदिर पक्षतः ICPR पक्षतश्च हृत्पूर्वकं स्वागतं व्याहरामि। एवं अस्मिन् दिवसे अध्यक्षस्थानं अस्मिन् दिवसे विषय डॉक्टर धनञ्जय आचार्यः पूर्णप्रज्ञे विद्यापीठे कृताध्ययनः। इदानीं पेजावर मठाधीशैः स्थापितायां
वेद वेदांत अध्ययन शोध संस्थायां निदेशकत्वेन नियुक्तोऽस्ति। एते नैकशास्त्र प्रवीणाः, विशेषतः न्यायशास्त्रे प्राप्त प्रागल्भ्याः। अन्यान्य गोष्ठीषु विद्वत्पूर्ण प्रबंध मंडनेन प्रथितचराः सन्ति। अस्माकं चिरपरिचिताश्च वर्तन्ते। एतेषां संशोधन मंदिर पक्षतः युष्मत् पक्षतश्च हृत्पूर्वकं स्वागतं व्याहरामि। एवं अस्यां गोष्ठ्यां धृतभागेभ्यः महाभागेभ्यः सर्वेभ्यः हृत्पूर्वकं स्वागतं व्याहृत्य वाग्व्यापारात् विरमामि। सर्वेषां स्वस्ति भूयात्। रंगनाथ कट्टी आचार्य महाभागेभ्यः धन्यतावचनानि समर्पयामि। तेषां स्वागतवचनेन सर्वेपि तुष्टाः इति मत्वा इदानीं गुरुराज कल्कूराचार्यं प्रार्थयामि ते स्वीयं विषयं निरूपयन्तु इति। अनंत कल्याण गुणैकराशिं अशेष दोषोज्झितमप्रमेयं मुमुक्षुभिः सेव्यमनंत सौख्य प्रदं रमेशं प्रणमामि नित्यम्। पादाम्बुजासक्तः करुणापूरशीतलः मध्वाक्यो मरुदंशो मे संतापान् हन्तु सन्ततम्। आनन्दतीर्थोपदिष्टो विधिर्नारायणाह्वयः प्रदर्शितो येन सम्यक् जयतीर्थं समाश्रये। श्रीमदानन्दतीर्थार्य स्वामिनः कमलापतेः प्रीतये क्रियते व्यासयतिना तर्कताण्डवम्। तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अध्यक्षवर्येभ्यः एवं अत्र समुपस्थितेभ्यः विद्वत्तल्लजेभ्यः सश्रद्धं प्रणिपत्य तर्कताण्डव ग्रंथ अधिकृत्य अपौरुषेयत्ववादे तत्र पौरुषेयत्व समर्थ साधक युक्ति विषयेषु किंचिदिव वक्तुम् उत्सहे। तत्र वेदानां पौरुषेयत्वं मन्यन्ते नैयायिकः। अतः उदयनाचार्यः उदयनाचार्याणां कुसुमाञ्जलि ग्रन्थे मणिग्रन्थेषु तदर्थ साधक युक्तयः अनेकाः युक्तयः उपलभ्यन्ते। तेषां संग्रहः तर्कताण्डवकारैः व्यासतीर्थ श्रीमच्छरणैः बहुधा कृतमस्ति। तत्र कालानुसारं यत्किञ्चित् अत्र वक्तुम् अहम् उत्सहे। प्रप्रथमतः वेदानां पौरुषेयत्वे आगमः एव प्रमाणम्। तत्र ऋचः सामानि जज्ञिरे तस्मात् तत्र अग्नेर्ऋग्वेदो अजायत वायुर्यजुर्वेदः आदित्यात् सामवेदः इति अजायत इति जनिप्रादुर्भावं नाम जननं श्रूयते। वेदस्य जनिः श्रूयते। तदा जनिः यदा यस्य तस्मात् जनेः सत्त्वात् जननस्य सत्त्वात् वेदस्य पौरुषेयत्वं स्वयं वेदेनैव अभिहितमस्ति इति कृत्वा तत्र पौरुषेयत्वम् अङ्गीकर्तव्यं भवेत्। एवं वेदस्य ईश्वराधीन उत्पत्तिकत्वमपि अङ्गीकर्तव्यं। यतोहि वेदो नाम वर्णानां क्रमविशिष्ट वर्णानां समूहः एव वेदः। परन्तु क्रमः विभु वर्णाः विभवः नित्याश्च। तर्हि क्रमो नाम अभिहितो नाम आनुपूर्वी विशिष्टः आनुपूर्वी एव। एकस्यानन्तरम् अपरः अपरस्यानन्तरम् अपरः इति आनुपूर्वी एव आनुपूर्वी विशेषः एव क्रमः। स च क्रमः नाम विभुपदार्थेषु न सम्भवति। देशतः क्रमः नैव सम्भवति। यथा सर्वत्र व्याप्ताः वर्णाः। एवं कालतः अपि वक्तुं न शक्यते। सर्वकालेषु अस्ति नित्याः वर्णाः।
तर्हि नित्येषु वर्णेषु विभवात्मकपदार्थेषु वर्णेषु तर्हि तत्र क्रमः न सम्भवति इति कृत्वा अवश्यम् उत्पत्तिकत्वं वक्तव्यम्। ईश्वराधीन उत्पत्तिकत्वं कर्मस्य अस्ति। अतः प्रथमं तावत् ईश्वरेणैव उच्यते अयं वेदः। तदधीनत्वेन अन्यैः सर्वैः उच्चार्यते वेदः इति कृत्वा वेदस्य पौरुषेयत्वम् अवगन्तव्यम्। तृतीया युक्तिः उदयनाचार्यैः कुसुमाञ्जलौ एव उक्तमिदं। तत्र अनेकानि वचनानि निन्दावचनानि सन्ति वेदेषु श्रूयन्ते। एवं स्तुतिवाक्यानि वायुर्वैक्षेपिष्टा देवता वायुमेव स्वेन भागते येन उपधावति इत्यादि स्तुतिवाक्यान्यपि श्रूयन्ते। तथा स्तुतिवाक्यानां तावत् उपादान अभिप्रायपूर्वकत्वं नाम सर्वत्र स्तुतिः यद् विधीयते तस्य खलु स्तुतिः क्रियते। विधेयस्य स्तुतिः एव क्रियते। किमर्थं? विधेये प्रवृत्तिर्भवतु प्राशस्त्यज्ञानेन विधेये नाम निरङ्कुश अप्रतिबद्ध प्रवृत्तिर्भवतु इत्याकारक इच्छया एव खलु स्तुतिवचनानि प्रवृत्तानि। तर्हि एतादृशी इच्छा उपादान अभिप्रायः कस्मिंश्चित् कर्तरि एव स्यात्। तर्हि तत्पूर्वकत्वमेव वचनानाम् अस्ति इति कृत्वा वेदस्य पौरुषेयत्वं वक्तुं शक्यते इति। अनन्तरं मीमांसकैरपि इदम् अङ्गीकृतं। तत्र युक्तिद्वयं जैमिनिमहर्षिभिरेव सूत्रकारैः कण्ठतः उक्तं। वेदाश्चैके सन्निकर्षं पुरुषाख्याः इत्यत्र नाम वेदान् ये केचन सन्निकर्षं नाम सन्निकृष्टकालान् इत्यस्य कृतकान् वदन्ति। पुरुषाख्याः नाम पुरुषेण आख्यायन्ते इति पुरुषाख्याः। वेदः कथयति वेदाः पुरुषेण हि समाख्यायन्ते तस्मात् पुरुषाख्याः इति उच्यते। काटकं कालापकं पैप्पलादकम् इति समाख्यायन्ते। समाख्या नाम यौगिकशब्दः। स च यौगिकशब्दः कथं विशेषणीकृत्य एव वेदः उच्यते। सा भागः उपनिषद्भागः उच्यते काटकमिति। ननु अत्र अवश्यं काटकानि समाख्य कर्तृकार्यभावरूपसम्बन्धपरा एव इति वक्तव्यमिति कोऽयं निर्बन्धः? प्रवचनाद्यर्थान्तरपरत्वमपि प्रवचनमादायापि तत्र प्रवचनं कठेन प्रोक्तम् इति कृत्वा काटकम् इत्यपि वक्तुं शक्यते। इति चेत् सत्यं समाख्यया तथा वक्तुं न शक्यते। कर्तृकार्यभावरूपसम्बन्धमादायैव काटकमिति समाख्या उपपद्यते इति वक्तव्यम्। यतोहि समाख्या नाम तत् प्रवचननिमित्ता समाख्या नैव सम्भवति। विशेषणं हि असाधारणं भवति इति यद् विशेषणं भवति तत् असाधारणं भवेत्, व्यावर्तकं भवेत्। प्रवचनं तु सर्वैः क्रियते। किं घटेन अन्यैरपि प्रवचनं क्रियते एव। अतः प्रवचनस्य असाधारणत्वं नास्ति। भवितव्यं हि विशेषणेन असाधारणेन। अतः कर्तृप्रापिका एव समाख्या भवति। कर्ता तु असाधारणो भवितुमर्हति। अन्यः कर्ता कोऽपि नास्ति, कट एव कर्ता इति। तस्मात् वेदाश्च एके सन्निकर्षं कृतकम् आहुः पुरुषाख्याः नाम पुरुषरूप पुरुषैः आख्यायन्ते समाख्या अस्ति इति कारणात्। एवं हेत्वन्तरमपि अभिहितम् अनित्यदर्शनाच्च। इदम् उदयनाचार्यैरपि सङ्गृहीतमेव। अनित्यदर्शनाच्च तत्र वेदार्थाः जननमरणवन्तः वेदार्थाः श्रूयन्ते। बबरः प्रावाहणिः अकामयत इत्यादयः। तत्र जननमरणवतां प्रवाहणाद्यपत्यानां बबरादीनां
वेदे प्रतिपादनमस्ति। तस्मात् तेषाम् उत्पत्त्यनन्तरमेव वेदस्य जन्म अस्ति इति प्रतीयते। तस्मादपि वेदस्य नित्यत्वं नास्ति, पौरुषेयत्वं प्रतीयते। अतः वेदस्य पौरुषेयत्वं युक्तिद्वयेन, एकम् अनित्यदर्शनात् समाख्यावशात् च वेदस्य अनित्यत्वं प्रतीयते। अनन्तरं वेदे तावत् अस्मत् इष्मत् शब्दाः तत्र तत्र श्रूयन्ते। अहं स्वयमिदं वदामि इति तत्र अस्मदिष्मदादि शब्दाः तत्र श्रूयन्ते। एवञ्च अनन्तरं माम् उपास्व इत्यपि श्रूयते। यदि अस्मदादि शब्दाः श्रूयन्ते चेत् स्वतंत्र वक्तृपरत्वम् अवश्यम् अङ्गीकर्तव्यम्। यदि स्वतंत्र वक्ता न स्यात् चेत् अस्पश्शब्द शब्दार्थः कः स्यात्? अन्य कोऽपि नास्ति। यः अस्पश्शब्दार्थः स एव खलु अहमिति शब्दं प्रयोगं कः कुर्यात्? यः वक्ति स एव कुर्यात्। तर्हि तस्मात् सः वेदभागः तत्कर्तृकः एव इति भवेत्। तस्मात् परन्तु तथा न यजमानेन उच्यमानम् इदं पदं वेदेन अनुद्यते इति वदामः इत्यपि वक्तुं न शक्यते। क्वचित् माम् उपास्व इति उपासनाविधयः सन्ति। तर्हि तत्र सर्वज्ञेन परमात्मा एव वक्ति माम् उपास्व इति, तत्र अस्मत्शब्दप्रयोगः अस्ति। तर्हि परमात्मकर्तृकत्वं वेदेनैव प्रतीयते इति अस्मदुष्मशब्दार्थ बलादपि वक्तुं शक्यते। एवमेव तत्र यत्तत् शब्दाः अपि वर्तन्ते वेदे, यत्तत् शब्दबलादपि तत्र यश्छन्दसां वृषभो विश्वरूपः छन्दोऽप्योऽद्यवतात् सम्बभूव समेद्रो मेधया स्पृणोतु इत्यत्र यत् तत् इत्यादि शब्दाः श्रूयन्ते। यच्छब्दस्य कुत्र शक्ति इत्युक्ते स्वतंत्र वक्तृनिष्ठा बुद्धिविषये शक्तिः, तमेव परामृशति तच्छब्दः। तर्हि स्वतंत्र वक्तृनिष्ठ बुद्धिविषयविषयकः जातः वेदः, तर्हि तत्कर्तृकत्वम् अवश्यम् अङ्गीकर्तव्यं भवति इति यत्तदोः प्रयोगात् अवगन्तुं पौरुषेयत्वमपि अनुमातुं शक्यते। एवम् अनेकानि अनुमानानि तत्र मणिकारैः उदयनाचार्य प्रभृतिभिः अनेकानि अनुमानानि उक्तानि वर्तन्ते। तत्र कानिचन अनुमानानि वेदः पौरुषेयः वाक्यत्वात् लौकिकवाक्यवत्, तत्र पौरुषेयत्वं नाम किं, तस्य परिष्कारः इत्यादिकं ग्रन्थे बहुधा उक्तमस्ति। परन्तु पौरुषेयत्वं नाम सकर्तृकत्वरूपं वा अथवा अर्थमुपलभ्य रचितत्वरूपं वा, सर्वत्र दोषः तदीय ग्रन्थेषु साधक नाम पौरुषेयत्व साधक अनुमानस्य ये दोषाः आयान्ति, व्यभिचारादयः अनुमानदोषाः, ते सर्वे तस्मिन्नेव ग्रन्थे परिकृताः सन्ति। मणिकारैरपि उक्तं वेदः सजातीय उच्चारण अनपेक्ष उच्चरित जातीयः वाक्यत्वात् सम्मतवत् इत्यपि अनुमानमेकम्। अनन्तरं वेदत्वं सजातीय उच्चारण अनपेक्ष उच्चरित वृत्ति महाजन परिग्राह्यतावच्छेदकत्वेन वाक्यवृत्तित्वात् भारतत्ववत् इति इत्यादीनि अनुमानानि तत्र तत्र उक्तानि सन्ति। अनेकानि अनुमानानि उक्तानि, तत्र कानिचन अनुमानान्येव मया अत्र अभिहितानि वर्तन्ते इत्युक्त्वा विरम्यते। ओम्। आचार्येभ्यः कल्कुराचार्य महाभागेभ्यः धन्यतावचनानि समर्पयामि। तेषाम् अनुवादेन वयं धन्याः इति वदामि। इदानीं धनञ्जयाचार्यः स्वविषयस्य निरूपणं करोति। अत्र प्रश्नानाम् अवकाशः अपि वर्तते, परन्तु अन्ते प्रश्नानाम् अवकाशः वर्तते। ये केपि प्रश्नान् प्रष्टुम् इच्छन्ति चेत् अत्र मेसेज् अपि कर्तुं शक्नुवन्ति अथवा अत्रैव सूचनां दातुं शक्नुवन्ति। आचार्यान् प्रार्थये स्वविषयस्य मण्डनं कुर्वन्तु। श्रीगुरुभ्यो नमः। हरिः ओम्।
पारं भवाख्यजलधेर्भुवनैकसारम् स्वैरङ्कृतोरुविधवेदपथप्रचारम् आरञ्जितामरजनं सुखचिच्छरीरम् धीरं स्मरामि हृदि सत्यवती कुमारम् तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट चक्रवर्तिनम्। सर्वप्रथमं परमपूज्यान् विश्वप्रसन्नतीर्थ श्रीचरणान् प्रणमामि। अद्य संगोष्ठ्याम् आध्यक्षम् अलङ्कुर्वाणाः सन्ति डॉक्टर नारायणाचार्यवर्याः। तेषां चरणनलिनयोः साष्टाङ्गपातं प्रणमामि। एवं चिन्तयामि अस्यां संगोष्ठ्यां बहवः विद्वांसः समुपस्थिताः इति। तान् सर्वानपि शिरसा वन्दे। एवं सर्वानपि श्रोतॄन् अभिनन्दामि। अत्र मम अयं विषयः अद्य उपस्थापनीयः अस्ति। वेदस्य अपौरुषेयत्वम् इति। अपि च अपरः विषयः अस्ति। अत्र संगोष्ठ्यां मत्तः पूर्वं डॉक्टर फल्कूर् गुरुराजाचार्य महाभागेन पौरुषेयत्वं समर्थितम्। तस्य विमर्शोऽपि तर्कताण्डवग्रन्थे श्रीमद्व्यासतीर्थ श्रीमच्चरणैः कथम् अयं विषयः विमृष्टः इत्यपि अहं वक्तुम् अत्र उपस्थितः। प्रथमं तर्कताण्डवे व्यासतीर्थ श्रीमच्चरणाः कथं वा वेदानाम् अपौरुषेयत्वं समर्थितवन्तः इति विषयम् उपस्थापयामि। प्रायः तदा एव नैयायिकग्रन्थेषु ये पौरुषेयत्व साधकाः हेतवः वर्णिताः तेषां समाधानमपि लप्स्यते इति अहं चिन्तयामि। प्रायः सर्वेपि जानन्त्येव विद्वांसः मीमांसकाः अपि अपौरुषेयत्वं मन्यन्ते वेदानाम्। एवं वेदान्तत्रयेपि अपौरुषेयत्वम् अङ्गीकृतम्। किन्तु मीमांसकाः निरीश्वराः त्रयोपि वेदान्तिनः त्रयोपि आचार्याः ईश्वरं मन्यमानाः अपौरुषेयत्वं समर्थयन्ते इति अयं विशेषः अस्ति। तत्रापि आचार्यत्रयेषु अपि श्रीमध्वाचार्यः स्वग्रन्थेषु नितरां तत्र तत्र अनुव्याख्याने ब्रह्मसूत्रभाष्ये विष्णुतत्त्वविनिर्णये तत्त्वसङ्ख्याने च वेदानाम् अपौरुषेयत्वं समर्थयति। तदनुसृत्य श्रीमद् जयतीर्थ चरणः अपि तेन उपदिष्टमेव पन्थानम् अनुगच्छन् इतोपि अपौरुषेयत्वं समर्थयते। मध्वाचार्येण एवं श्रीमज्जयतीर्थमुनिना च यत् अपौरुषेयत्वं समर्थितं कालानुगुणं तस्य किञ्चित् परिवर्तनं कृत्वा ये नैयायिकाः आनुमानिकाः इति प्रसिद्धाः तान् नैयायिकान् अनुमानद्वारा एव विमृशन्ति व्यासतीर्थ श्रीमच्चरणाः।
अपौरुषेयत्वं व्यासतीर्थश्रीमच्चरणैः एवं समर्थ्यते। तैः अनुमानम् एवं निर्दिष्टमस्ति। केवलम् अनुमानम् उक्त्वा तदाशयम् अहम् अग्रे विवृणोमि। ज्योतिष्टोमस्य स्वर्गसाधनत्वं पौरुषेय शब्द अप्रमाणकत्वे सति ज्योतिष्टोमस्य स्वर्गसाधनत्वं पौरुषेय शब्देतर प्रमाणकः पौरुषेय शब्द अप्रमाणकत्वे सति सप्रमाणकत्वात् इति अनुमानम् अस्ति। अस्य आशयः एवमस्ति। वेदेषु स्वर्गादि उद्दिश्य ज्योतिष्ठोमादयः विधीयन्ते। प्रेक्षावन्तोऽपि एतानि सर्वाणि अद्यापि अनुतिष्ठन्ति। तर्हि यदि प्रेक्षावन्तः स्वर्गादि उद्दिश्य यागादि कुर्वन्ति तर्हि तत्र किमपि प्रमाणं भवेत्। किं वा प्रमाणं? क्रियमाणेन ज्योतिष्टोमयागेन पुण्यम् उत्पद्यते। तेन च पुण्येन वयं सर्वेपि स्वर्गं प्राप्नुमः इति धिया खलु प्रेक्षावन्तः यागं कुर्वन्ति। तर्हि ज्योतिष्टोमयागेन धर्मः उत्पद्यते इति सर्वेपि श्रद्धालवः सन्तः यागादिकर्म कुर्वन्तः सन्ति। तर्हि तत् कथम् अस्माभिः अवगम्यते? अत्र प्रत्यक्षं प्रमाणं न भवितुमर्हति। अस्माकं प्रत्यक्षं दूरस्थमेव वस्तु ज्ञातुं न प्रभवति। एवं व्यविच्छिन्नं च वस्तु द्रष्टुं न शक्नोति, ज्ञातुं न शक्नोति। एवं चेत् धर्मादि कथं वा अस्माकम् इन्द्रियगोचरं भवेत्? तर्हि योगिनां प्रत्यक्षमस्ति धर्मादिविषये। धर्मादिविषये योगिनां प्रत्यक्षमस्ति। योगिनः धर्मादि जानन्ति इति पुनः यदि वेदः प्रतिपादयति तदा एव अस्माभिः ज्ञातुं शक्यते, न अन्यथा। अतः अस्मिन् विषये योगिनां प्रत्यक्षमपि न सम्भवति। प्रमाणान्तरेण योगिनां प्रत्यक्षम् अस्ति इति चिन्तयामः तर्हि तेन च प्रत्यक्षेण ते यागादिषु प्रवर्तन्ते। किन्तु अस्माकं किम् आयाति? वयमपि यागादिषु अत्र इदानीमपि प्रवृत्ताः। तर्हि योगिनां प्रत्यक्षेण अस्माकं प्रवृत्तिः कथं वा भवति इति कश्चन प्रश्नः। अपि च धर्मादि कस्य वा प्रत्यक्षं? प्रत्यक्षं तु नास्ति। अस्मादि प्रत्यक्षमपि नास्ति, योगिनापि प्रत्यक्षं नास्ति। तर्हि अनुमानम् एवं वक्तव्यं, धर्मादिकं कस्यचित् प्रत्यक्षं वस्तुत्वाद् घटवत् इति अनुमानेन धर्मादिकं साधनीयं भवति। किन्तु अत्र पक्षः धर्मादिकं कस्यचित् प्रत्यक्षम्। इदानीं प्रश्नः धर्मादिः कथं सिद्ध्यति इत्येव। यः सिद्धः स एव पक्षः भवितुमर्हति, नान्यः। तर्हि धर्मादिकं पक्षीकृत्य अनुमानेन कस्यचन प्रत्यक्षमस्ति, तस्य च प्रत्यक्षस्य विषयः धर्मादिः इति साधयितुं न शक्यते। अतः अनुमानस्यापि अवकाशः नास्ति। तर्हि यदि अपौरुषेयवाक्यं न अङ्गीकुर्मः ततः पूर्वं केवलं पौरुषेयवाक्यमेव अत्र प्रमाणं भवितुमर्हति। तर्हि पौरुषेयवाक्येन धर्मादिसिद्धिर्भवति इति चेत् तथा न भवितुमर्हति। कुतः? वाक्यस्य प्रामाण्यं तावत् वक्तुः आप्तत्वनिश्चये भवति। तर्हि वक्तुः आप्तेः निश्चयः तदा भवितुमर्हति यदा कस्मिंश्चन वक्तरि अज्ञानं नास्ति, प्रमादः नास्ति, तस्य करणपाटवम् अस्ति इत्यादि विषयाः यदा सिद्धाः भवन्ति तदा तेन वक्त्रा उच्चरितं प्रमाणं भवति।
तर्हि धर्मादेः सिद्ध्यर्थं कस्मिंश्चन पुरुषे, स च पुरुषः बुद्धः वा भवतु, जिनः वा भवतु, ईश्वरः वा भवतु, यः कोऽपि भवतु, तस्मिन् पुरुषे एतत् सर्वं कल्पनीयं भवति। तदपेक्षया यदि वेदे अपौरुषेयत्वम् अङ्गीकुर्मः तर्हि एतेषां सर्वेषामपि कल्पनायाः अवकाशः नास्ति, कल्पनागौरवं नास्ति, लाघवम् अस्मिन् पक्षे अस्ति। यत्र सिद्धान्ते वाक्यानाम् अपौरुषेयत्वम् अर्थात् वेदस्य अपौरुषेयत्वम् अङ्गीकुर्मः तर्हि तथा च एतत् सर्वं अस्य अनुमानस्य मया पूर्वोक्तस्य अनुमानस्य आशयः अस्ति। एतत् सर्वं संगृह्य श्रीमन्मध्वाचार्यैः तत्त्वनिर्णयग्रन्थे प्रतिपादितमस्ति अपौरुषेयवाक्य अङ्गीकारेण किञ्चित् कल्प्यम्। एवञ्च धर्मादिसिद्ध्यर्थं प्रेक्षावतां प्रवृत्तेः यः उद्देशः धर्मादिः तस्य सिद्ध्यर्थम् अवश्यं किञ्चित् अपौरुषेयं वाक्यम् अङ्गीकरणीयमेव इति अपौरुषेयत्वं वेदस्य अङ्गीकरणीयमेव इति। अपि च तर्हि ईश्वरः कथं वा सर्वज्ञः भवेत् इत्यादिकः आक्षेपः भवति, किन्तु ईश्वरः अस्मिन् विषये आधुनिक अध्यापकः यथा आधुनिकः अध्यापकः स्वगुरोः सकाशात् यत् जानाति तदेव स्वशिष्येभ्यः अपि उपदिशति। तेनैव क्रमेण, तेनैव स्वरेण, तेनैव वर्णेन विशिष्टं वेदं स्वयं यादृशं गुरोः सकाशात् स्वयं अधीतवान् तमेव वेदं स्वशिष्याय यथा उपदिशति तथैव ईश्वरोऽपि पूर्वकल्पे यैर्वर्णैः यैस्वरैः यैः क्रमैः विशिष्टः वेदः तमेव वेदं सर्गादौ ब्रह्मादीन् प्रति उपदिशति इति वेदस्य अपौरुषेयत्वम् अङ्गीकारे अयं विशेषः अस्ति। अपि च अन्यानि बहूनि अनुमानानि तत्र तर्कताण्डवग्रन्थे व्यासतीर्थश्रीमच्चरणैः प्रदर्शितमस्ति। प्रत्यक्षन्याय अमूला मन्वादिस्मृतिः प्रमाणमूला प्रमाणभूतस्मृतित्वात् न्यायमूलस्मृतिवत् इति एकम् अनुमानम्। अपि च एवं नियतैर्कप्रकारकत्वं वेदः कालभेदेन अनियत आनुपूर्विकः न भवति दोष अमूलकत्वे सति प्रमामूलकत्वरहितत्वात् गगनवत् इत्यादिषु अनुमानेषु तैः वेदः अपौरुषेयः अर्थात् वेदे क्रमव्यत्यासः न भवति, कदापि क्रमव्यत्यासः न भवति इति वेदस्य अपौरुषेयत्वं समर्थयन्ते। अपि च अपरा च युक्तिरस्ति यथा महाभारतस्य यदि एतादृशस्य निरन्तरम् अविच्छिन्न परम्परा अध्ययन परम्परायां यः वेदः लभ्यते तस्य च यदि कर्ता स्यात् तर्हि सर्वेपि अध्यापकाः सर्वेपि शिष्याश्च तम् अवश्यं स्मरेयुरेव। तस्य स्मरणं कृत्वा एव यः वेदस्य कर्ता अस्ति, यथा वयं महाभारतस्य अध्ययनं कुर्मश्चेत् तर्हि आदौ तत्कर्तुः वेदव्यासस्य स्मरणं कुर्मः, रामायणस्य अध्ययनं कुर्मः, तत्कर्तुः वाल्मीकेः स्मरणं कुर्मः। तर्हि एतादृशस्य निरन्तर अध्ययन परम्परायाम् आगतस्य वेदस्य यदि कर्ता स्यात् तर्हि सर्वेपि अध्ययन परम्परायां तस्य स्मरणम् अवश्यं कुर्युरेव। अतः वयं जानीमः वेदस्य कश्चन कोऽपि कर्ता नास्ति इति। तत्र यत्किञ्चिदपि सुभाषितं स्यात् तस्य कर्ता कः अस्ति इति वयं न जानीमः। तथापि वदामः, सर्वेपि वदामः। यथा केनचन विमर्शकेन उच्यमानं मया श्रुतं,
किञ्चित् सुभाषितं बहु प्रथितमस्ति। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति एतत् सुभाषितं बहु प्रसिद्धमस्ति। किन्तु अस्य कर्ता कः इति अस्माभिः न ज्ञातं। केचन वदन्ति रामायणे इति, रामायणेपि न दृष्टं, हनुमन्नाटके इति वदन्ति, तत्रापि न दृष्टम्। एतादृशे कानिचन सुभाषितवाक्यानि तत्र तत्र समुपलभ्यन्ते। किन्तु यः वेदः अध्ययनपरम्परया आगतः अस्ति, इदानीमपि अध्येयमानः अस्ति, अध्येष्यमाणश्च भविष्यति, अध्येष्यमाणश्च भवति। तस्य यदि कर्ता स्यात् तर्हि अवश्यं जनाः तस्य स्मरणं कुर्युरेव। सः नास्ति, अतः एव अपौरुषेयत्वं, तस्य कर्ता नास्ति इति अपौरुषेयत्वं। तस्य क्रमे कोऽपि कदापि व्यत्यासः न भवति इति कारणेन वेदस्य अपौरुषेयत्वं मन्यन्ते द्वैतदर्शने इति अपौरुषेयत्वविचारे मम अभिप्रायम् उक्त्वा अत्र मणिग्रन्थे वा कुसुमाञ्जलौ वा तत्र ये आक्षेपाः समुद्घाटिताः अपौरुषेयत्वविचारे अथवा पौरुषेयत्वसमर्थनार्थं तदपि किञ्चिदहं वदामि। अत्र पूर्वमुक्तमस्ति अग्नेः ऋग्वेदो अजायत इत्यादि जनि वचनानि सन्ति। ऋग्वेदः अजायत इति स्वयं वेदे एव जनिबोधकानि वाक्यानि सन्ति, अतः वेदस्य अपौरुषेयत्वम् अङ्गीकर्तुं न शक्यते इति। अत्र अजायत इति सर्वदा एवं वदामः। यदि कश्चन पुरुषः उत्पद्यते सोऽपि अजायत इत्येव उच्यते, किन्तु सर्वेपि जानन्त्येव चेतनः नित्यः इति। यदि नित्यः चेतनः अजायत, देवता तस्य जनिः नास्ति इति सर्वोऽपि जानाति लोकः, तथापि लोकः व्यवहरति सः देवः भूमौ उत्पद्यते इति अथवा उदपद्यत इति च। तर्हि को वा अर्थः एतेषां वचनानां? यत्र यत्र उत्पत्तिवचनानि सन्ति, उत्पत्तेः प्रमाणविरोधः अस्ति, तत्र व्यक्त्यपेक्षया एतानि सर्वाण्यपि वचनानि योजनीयानि भवन्ति। अग्नेः ऋग्वेदः अजायत इत्यस्य अग्निनामकया देवतया ऋग्वेदः अभिव्यक्तः इत्येव तस्य अर्थः, न तु उत्पद्यत अथवा उदपद्यत इति तस्य अर्थः न भवति। एवं तस्य अर्थः वर्णनीयः इति अहं चिन्तयामि। एवमेव तत्र वेदेषु अहमादिशब्दाः श्रूयन्ते। यदि वेदस्य कश्चन कर्ता न स्यात् तर्हि अहमादिशब्दानां प्रयोगः व्यर्थः एव स्यात्। कुतः अहं शब्दः तस्मिन् प्रयुज्यते यः स्वतन्त्रः वक्ता अस्ति, तस्मिन् अहं शब्दस्य शक्तिः अस्ति। तर्हि शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा इत्यादिषु वाक्येषु अस्मच्छब्दः अहमादिशब्दाः प्रयुज्यन्ते। अतः कश्चन स्वतन्त्रः वक्ता स्यात् इति तेषाम् आशयः अस्ति। भवतु नैयायिकैः उक्तरीत्या एव वेदस्य पौरुषेयत्वं मन्यामहे। किन्तु एतद् वाक्यमस्ति, यदि अहं शब्दस्य यः स्वतन्त्रम् उच्चारयति वाक्यं तस्मिन् शक्तिः इति भवन्तः चिन्तयन्ति, तेनैव कारणेन वेदस्य पौरुषेयत्वं भवन्तः मन्यन्ते, तर्हि एतादृशम् एकं वाक्यमस्ति। गीतायां वयं शृणुमः, किन्नो राज्येन गोविन्द, अथवा शिष्यस्तेहं शाधिमां त्वां प्रपन्नम् इति शिष्यस्तेहम् इति अहं शब्दः तत्र श्रूयते। इदं वाक्यं कः वदति? अर्जुनः वदति इति सार्वजनीनः अयं विचारः। किन्तु श्लोकस्य कर्ता कः? वेदव्यासः। तर्हि शिष्यस्तेहम् इति अहं शब्दस्य कुत्र शक्तिः? अर्जुनेनैव शक्तिः। किन्तु यः स्वतन्त्रम् उच्चरति वेदव्यासः,
तस्मिन् शक्तिः इत्यागतं खलु। तर्हि शिष्यस्तेऽहम् इति वेदव्यासः वदति वा? नैव। एतत् एवञ्च अनया दृष्ट्या अस्माभिः नैव चिन्तनीयम् इति। अपि च एवं लौकिकवाक्येपि कुमारसम्भवादिषु रघुवंशादिष्वपि एवं दृश्यते। वाच्यस्त्वया मद्वचनात् स राजा, मद्वचनात् सः राजा वाच्यः इति सीता लक्ष्मणं प्रति वदति। तर्हि तत्र अहं शब्दस्य सीता इति अर्थो वा व्यासः कालिदासः इति अर्थो वा? अस्य वाक्यस्य अस्य श्लोकस्य कर्ता तु कालिदासः एव। तर्हि यदि स्वतन्त्र उच्चारये तर्हि शक्तिः, तर्हि कालिदासः इति अर्थः स्यात्। अतः तर्हि एतादृशानां वाक्यानां वेदेपि एतादृशाः अहमादिशब्दाः श्रूयन्ते। तर्हि को वा अर्थः एतेषां? यदि अपौरुषेयः तर्हि अहमादिशब्दाः कथं प्रयुज्यन्ते इति प्रश्नस्तु तथैव अवतिष्ठते। तस्य उत्तरम् एवमस्ति। वयं वेदेषु पुरुष अभिप्रायप्रवेशः एव नास्ति इति नैव वदामः। यदा अहं शरीरं मे विचर्षणम् इति वदामि, भूयिष्ठान्ते नम मुक्तिं विधेम इति यदि वदामि, तर्हि मम इव आशयः तत्र भाति। यदि अयम् अभिप्रायः न अङ्गीक्रियते, तर्हि वेदस्थाः सर्वाः अपि प्रार्थनाः, सर्वे अपि संकल्पाः व्यर्थाः प्रसज्येरन्। अतः अवश्यं पुरुषप्रवेशः अस्त्येव। तत्र वाक्येषु पुरुषप्रवेशः अभिप्रायप्रवेशः अस्त्येव इति सिद्धान्तः अस्ति। तर्हि अपौरुषेयत्वं नाम नियतैकप्रकारकत्वम् इत्येव तस्य आशयः। एवम् उत्तम पुरुषप्रयोगः, निन्दावचनानि, निन्दास्तुतिबोधकानि वाक्यानि इत्यत्र अत्र सर्वत्रापि पुरुष अभिप्रायप्रवेशः अस्त्येव। ईश्वरस्य एव अभिप्रायः अस्ति इत्येव चिन्तयामः, ननो हानिः। यत्र वायुर्वैक्षेपिष्ठा देवता इत्यादिषु वा रजतस्य निन्दा अथवा इत्यादिकं निन्दावाक्यानि किमपि सन्ति, तानि सर्वाण्यपि तत्र पुरुष अभिप्रायप्रवेशः अस्त्येव इति सिद्धान्तः। अपि च काठकं, तालापकम् इत्यादि शाखाविशेषाः सन्ति। तत्र समाख्यया सिद्धं भवति सकर्तृकत्वम् इति। यौगिकी संज्ञा समाख्या इति मीमांसकानां परिभाषा अपि अस्ति इति। किन्तु अत्र काठकं, तालापकम् इत्येतेषाम् अयमर्थः। काठकं नाम अयं मन्त्रः पठनामकेन ऋषिणा दृष्टः इति, कृतः इति नार्थः। यतः स्मृतौ एवं प्रतिपादितम् अस्ति, जन्मान्तरे श्रुतास्तासु वासुदेवप्रसादतः मुनीनां प्रतिभास्यन्ति भागेनैव न सर्वशः। कश्चन ऋषिः तपसि स्थितः अस्ति। भगवतः अनुग्रहेण भगवान् तस्य ऋषेः मनसि स्फोरयति। यं मन्त्रभागं भगवान् स्फोरयति स च मन्त्रभागः तस्य ऋषेः नाम्ना प्रसिद्धो भवति। यथा काठकम् इति वदामः, स च मन्त्रभागः पठनामकस्य ऋषेः मनसि भगवान् स्फोरयति इति कृत्वा स च मन्त्रभागः काठकः इति प्रसिद्धः इति तत्र आशयः वक्तव्यः। ये अनेन कारणेन सर्वदा तत्र सकर्तृकत्वम् अङ्गीकर्तुं न शक्यते। एवं तत्र अनुमानानि बहूनि मण्यादौ उक्तानि। वेदः पौरुषेयः वाक्यत्वात् लौकिकवाक्यवत् इति। पौरुषेयत्वम् अत्र पौरुषेयः इत्यस्य को वा अर्थः, सकर्तृकत्वं वा इत्यादिरीत्या प्रश्नान् कृत्वा श्रीमद्व्यासतीर्थश्रीमच्चरणाः तार्कताण्डवग्रन्थे समर्थितवन्तः। तमिमं सङ्गृह्य यथा काले मया निरूपिताः सन्ति। तत्र अध्यक्षमहाभागाः स्वकीय अध्यक्षं भाषणं
कर्तुं समुपस्थिताः सन्ति। अतः मम अल्पीयसा वाक्येन अल्पीयांशम् आशयम् अभिव्यज्य मम वाचम् उपसंहरामि। अत्र पुनः सर्वेभ्योऽपि विद्वेभ्यः नमांसि अर्पयामि। आचार्येभ्यः धनञ्जयाचार्येभ्यः धन्यवादाः। भवताम् अनुवादश्रवणेन वयं धन्याः। इदानीम् आचार्यः नारायणाचार्यः अध्यक्षभाषणं कुर्वन्ति। तेषामपि नमस्कारान् समर्पयामि। स्वकीयवचनैः अस्मान् तोषयन्तु इति प्रार्थयामि। प्रश्नोत्तराणाम् अवकाशः अस्ति वा? नास्ति चेत् अहम् अग्रे सारये। अस्ति आचार्य, परन्तु एक मेसेज् एकेपि न कृतवन्तः, न प्रेषितवन्तः। अस्तु अस्तु अस्तु। श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीमल्लक्ष्मी नृसिंहस्य श्रियं दिशतु मे नखः स्वभक्ताभीष्टदानाय समुपात्त दशाकृतेः योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाक्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। परमपूज्य विश्वप्रसन्नतीर्थ श्रीमच्चरणानां पदकमलयोः साष्टाङ्गं प्रणिपत्य एवं पूर्णप्रज्ञा संशोधनमन्दिरस्य निदेशकाः भवन्ति आचार्याः आनन्दतीर्थाचार्य नागसम्पिगे महाभागाः एवं उपनिदेशकाः अन्येपि विद्वांसः अत्र विराजन्ते। तान् सर्वानपि अहम् अभिवन्द्य एतावत्पर्यन्तं वेद अपौरुषेयत्व विषयम् अधिकृत्य भारतीय दार्शनिक अनुसंधान परिषदा तथा पूर्णप्रज्ञ संशोधना मंदिरेण च संयुक्त आध्वर्ये समायोजिते अस्मिन् कार्यक्रमे विचारः सञ्जातः। तत्र गुरुराजाचार्य कल्कुर् महाभागाः एवं धनञ्जयाचार्याः तर्कताण्डवम् आश्रित्य के विचाराः तत्र तर्कताण्डवे व्यासतीर्थ श्रीमच्चरणैः प्रधानतया निरूपिताः सन्ति। अपौरुषेयत्व विचारे विशेषतः तर्कताण्डव ग्रन्थः तत्त्वचिन्तामणि ग्रन्थस्य विमर्शनार्थमेव प्रवृत्तः इति कृत्वा तत्रस्थ विचाराः कथम् अत्र विमृष्टाः व्यासतीर्थ श्रीमच्चरणैः इति तैः सुष्ठु प्रतिपादितं विद्यते। तत्र वेदः अपौरुषेयः। अपौरुषेयस्य कस्यचित् वाक्यस्य अंगीकारः आवश्यको वा इति आदौ गुरुराजाचार्य महाभागैः वेद प्रमाणानि आश्रित्यैव आक्षेपः कृतः। वेदे एव अपौरुषेयत्व विरोधिनः अंशाः विद्यन्ते। कथं वा वेदः अपौरुषेयः भवितुमर्हति? स्वयं वेदः वदति नाहम् अपौरुषेय इति। तर्हि कथं वेदस्य अपौरुषेयत्वं सम्भवति इति गुरुराजाचार्यैः आदौ पौरुषेयत्व समर्थक अनुमानमपि प्रदर्शितं। तथा अग्रिमभाषणे धनञ्जयाचार्यैः तस्य
विमर्शनं कथं कृतं तर्कताण्डवग्रन्थे इति स्पष्टतया तर्कताण्डवग्रन्थकाराणाम् आशयः प्रतिपादितः। आहत्य कः अभिप्रायः अत्र विद्यते इति किञ्चित् यथा बुद्धि अहमपि संग्रहं कृत्वा किञ्चित् वक्तुम् इच्छामि। प्रायः वेदानाम् अपौरुषेयत्वं ये किञ्चित् दर्शनेषु प्रवेशवन्तः तेषां मनसि केचन प्रश्नाः अवश्यम् उद्भवन्ति। कुतो वा अपौरुषेय वेदस्य अंगीकारः कर्तव्यः? कुतः वेदाः सर्वज्ञेन केनचित् प्रणीताः इति न भवेयुः? अपौरुषेयम् इति किञ्चित् वाक्यं भवति वा? लोके कुत्रापि अस्माभिः तादृशं वाक्यं न श्रुतं भोः। कुत्रापि तादृशं वाक्यम् इत्युक्ते केनचित् प्रयुक्तमेव भवति तत्। अतः अपौरुषेयम् इति किमपि वाक्यं संभावितं वा इति असंभावनाशंका भवति मनसि। अपि च वर्णाः तावत् उच्चारणेन उत्पद्यन्ते, तदनन्तरं तेषां विनाशः अपि अनुभूयते। सर्वदा वर्णाः न श्रूयन्ते। कथञ्चित् वर्णानां नित्यत्वेपि यथा गुरुराजाचार्यैः उक्तं क्रमविशेषविशिष्टवर्णाः एव वेदः। वेदानां यः क्रमः भवति सः क्रमः तावत् वर्णानां यः क्रमः भवति सः क्रमः तावत् कृतक एव। क्रमस्य कृतकत्वात् वेदाः अवश्यं केनचित् पुरुषेण निर्मिताः एव भवन्ति इति वेदानाम् अपौरुषेयत्व विषये अस्माकं मनसि अनेके प्रश्नाः उद्भवन्ति। तत्र एकैकं वयं पश्यामः इदानीं। वेदस्य अपौरुषेयत्वं किमर्थम्? अपौरुषेयः वेदः कश्चन विद्यते इति किमर्थम् अङ्गीकर्तव्यम् इत्यत्र धनञ्जयाचार्यैः स्पष्टं प्रतिपादितं। तर्कताण्डवकारैः, विष्णुतत्त्वविनिर्णये जयतीर्थभगवत्पादैः, आचार्याणां वाक्यैः तावत् एतदेव सिद्धं भवति। अलौकिकानां पदार्थानां सिद्ध्यर्थं धर्मः, अधर्मः, जीवः, अदृष्टम्, ईश्वरः, स्वर्गः, नरकम् इत्यादि ये विषयाः सन्ति अथवा पदार्थाः सन्ति, तत्त्वानि सन्ति, एतेषां तत्त्वानाम् अङ्गीकारः तावत् विना प्रमाणं न शक्यते। किमपि प्रमाणं तत्र अपेक्षते, परन्तु अस्मदादि प्रत्यक्षं तावत् तत्र न समर्थम्। भवतु योगिनाम् इत्युक्ते योगिभिः दृष्टं यदस्ति तत् तैः उक्तम् इत्युक्ते कथं विश्वासः भवति तेषु? अतः ये आत्मानं दार्शनिकं मन्यन्ते तैः अवश्यम् अलौकिकपदार्थानाम् अङ्गीकारस्तावत् कर्तव्य एव। तत्सिद्ध्यर्थं शब्दप्रमाणं तत्र आवश्यकं भवति। यः शब्दः प्रमाणत्वेन स्वीकृतः स च शब्दः पौरुषेयः भवितुं नार्हति। कुतः? पौरुषेयेण शब्देन यदि भवन्तः एतत् सर्वं साधयितुम् इच्छन्ति तर्हि
पुरुषे विश्वासः भवेत् अस्माकं सर्वसम्मतः कश्चन सर्वज्ञः भवेत् सर्वसम्मतः सर्वज्ञः नास्ति बौद्धाः वदन्ति बुद्ध एव सर्वश्रेष्ठः इति जैनाः वदन्ति जिन एव नैयायिकाः तत्र वैशेषिकाः नवीननैयायिकाः सन्ति ते वदन्ति कणादः गौतमो वा इति वयं वदामः अस्माकम् आचार्याः एव सर्वश्रेष्ठः इति तर्हि सर्वसम्मतः कश्चन सर्वज्ञः नैव सिद्धः तादृशः सर्वज्ञस्य साधनमपि न सुकरं कुतः यदि अनुमानेन भवन्तः साधयितुम् इच्छन्ति तर्हि दृष्टान्तः अपेक्षते कुत्र वा दृष्टान्तः विद्यते अतः अज्ञान मिथ्याज्ञान विप्रलम्भ प्रमाद कर्ण अपटुत्व रहितः कश्चन सर्वज्ञः न अनुमानेन साधयितुं शक्यः तस्य साधनं नैव सिद्ध्यति अतः एतत् सर्वं कल्पयित्वा कश्चन सर्वज्ञः विद्यते इति तस्मिन् अज्ञानादिकं नास्ति मिथ्याज्ञानं नास्ति सः नैव विप्रलम्भकः प्रमादादिकं तस्मिन् न सम्भवति इत्यादिकं सर्वं कल्पयित्वा भवद्भिः पौरुषेयवाक्येन धर्माधर्मादिकं यदि साध्यते एतत् सर्वं कल्पना गौरव दोष दुष्टम् अतः तत् न समीचीनं परन्तु सिद्धः कश्चन शब्दः विद्यते शब्दसमुदायः विद्यते स एव वेदः कथं सः सिद्धः अनादिकालतः पूर्वतरम् एव इदम् अधीमहे अध्यापयामश्च इति अध्येतृभिः अध्यापकैश्च अपौरुषेयत्वेन सम्मतः शब्दः शब्दराशिः अथवा शब्दसमुदायः वर्णसमुदायः विद्यते अतः तादृशः अपौरुषेयवेदः अङ्गीक्रियते चेत् अलम् सर्वापि समस्याः परिहृताः भवन्ति इति अपौरुषेयस्य वेदस्य आवश्यकता विद्यते एव तथा सर्वज्ञेन केनचित् वेदः प्रणीतः इति वक्तुं न शक्यते तत् नैव सुलभसाध्यं बहु कल्पना तत्र करणीया भवति अपौरुषेयं वाक्यं किमपि संभावितं वा इति कदाचित् यतोहि लोके अस्माभिः नैव क्वापि अनुभूयते तादृशं वाक्यं विद्यते इति अह वदन्ति भोः लौकिकवाक्यस्य वेदवाक्यानां च अयमेव भेदः लौकिकवाक्यानि यानि सन्ति अथवा लौकिकाः ये ग्रन्थाः पौरुषेयाः ये ग्रन्थाः सन्ति तेषां प्रसिद्धिरस्ति कश्चन प्रयोक्ता विद्यते तत्र महाभारतस्य वेदव्यासः कर्ता भवति रामायणस्य वाल्मीकि इति एवं कुमारसम्भवादिग्रन्थस्य कालिदासः इति स्मृतीनां मनुस्मृतिः मनु महर्षिः अस्ति एवं अन्येषां समेषामपि ग्रन्थानां कश्चन कर्ता अत्यन्तं प्रसिद्धः एव विद्यते परन्तु वेदवाक्यानां तथा नास्ति क्वापि प्रसिद्धिः नास्ति तथा अयं वेदकर्ता इति कुत्रापि प्रसिद्धिः नास्ति इति एतदेव वैलक्षण्यं भवति लौकिकवाक्यानाम् अलौकिकवाक्यानां च इति लौकिकवाक्यवत् वेदवाक्यानाम् असंभावितम् इति वक्तुम् अपौरुषेयत्वम् असंभावितम् इति वक्तुं न शक्यते संभावितमेव एवं क्रमविशेषविशिष्ट वर्णानां वेदत्वात् क्रमस्य च कृतकत्वात् कथं वेदानाम् अपौरुषेयत्वम् इति प्रश्नः कृतः तत्रापि उत्तरमुक्तं तदेव उत्तरं भवति वेदानां नित्यत्वं वा अपौरुषेयत्वं वा
अस्माभिः सदातनत्वेन नोच्यते। आकाशवत् वेदः नित्यः इति कूटस्थनित्यत्वं नाङ्गीक्रियते, परन्तु वेदे पुरुषाभिप्रायप्रवेशः अपि विद्यते, क्रमविशेषः अपि विद्यते, परन्तु प्रवाहतः वेदानां नित्यत्वं तु विद्यते एव। अयं च सर्वेषाम् अभिप्रायः भवति, पूर्वतमम् अधीमहे अध्यापयामश्च इति प्रतीतिः सर्वेषां विद्यते इति शाश्वत एकप्रकारकत्वं। सर्वदा एकप्रकारकः भवति वेदः। तदेव आचार्यैः तत्त्वविनिर्णये, विष्णुतत्त्वविनिर्णये आचार्यैः ब्रह्माण्डपुराणवचनम् उल्लिख्य निरूपितमस्ति। नित्या वेदाः समस्ताश्च शाश्वताः विष्णुबुद्धिकाः सर्गे सर्गे अमुनैव एते उद्गीर्यन्ते तथैव च तत्क्रमेणैव तैः वर्णैः तैस्वरैरेव नान्यथा अतः श्रुतित्वम् एतासां श्रुत एव यतः अखिलैः श्रुताः इति तासां श्रुतिः इति शब्दः। श्रुतित्वं तासाम्। एवं वेदानाम् अपौरुषेयत्वं, तादृश अपौरुषेय वेदवाक्यैरेव धर्माधर्मादिसिद्धिः, ईश्वरसिद्धिः इत्यादिकम् आचार्यैः स्वीयग्रन्थेषु यन्निरूपितमस्ति तदाधारीकृत्य श्रीमज्जयतीर्थ श्रीचरणैः टीकाग्रन्थेषु यन्निरूपितमस्ति तत्सर्वं संगृह्य परेषां ये आक्षेपाः सन्ति तेषां विमर्शनं तर्कताण्डवग्रन्थे श्रीमद्व्यासतीर्थ श्रीमच्चरणैः सुष्ठु विमर्शनं विहितं, परेषाम् आक्षेपाणां तत्र विमर्शनं विहितम् इति यद्यपि सीमितकाले अस्मिन् सर्वं प्रतिपादयितुं वयं न शक्नुमः। त्रयः अपि मिलित्वा यत्किञ्चित् अत्र यत् वयं प्रस्तुतवन्तः तेन भवन्तः सर्वेपि सन्तुष्टाः इति मत्वा, यदि अत्र दोषाः सन्ति ते न परिगणनीयाः, यदि गुणाः सन्ति सर्वेपि सन्तोषम् अनुभवन्तु इति उक्त्वा एतादृशम् अवकाशं दत्तवद्भ्यः नागसम्पिगे महाभागेभ्यः अहं कृतज्ञतां वितीर्य विरमामि। विस्तरा। भोः श्रीनिधि। आचार्य नमस्कार। आचार्य आचार्येभ्यः धन्यवादान् समर्पयामि। इदानीं श्रीकान्त बैरी आचार्यः धन्यतावचनेन सर्वान् तोषयन्ति। तेषामपि धन्यतावचनानि समर्पयामि। कृष्णं वन्दे जगद्गुरुं। पूर्णप्रज्ञा संशोधन मंदिर द्वारा तथा ICPR द्वारा प्रचलितायाम् अस्यां तर्कताण्डवगोष्ठ्याम् अध्यक्षपदम् अलङ्कृत्य वेद अपौरुषेयत्वविचारे नूतनान् विषयान् प्रकटीकृतवद्भ्यः तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालय द्वैतविभागस्य सह प्राध्यापकेभ्यः डॉक्टर नारायणाचार्य महाभागेभ्यः हार्दिकीः कृतज्ञताः समर्पयामि। तथा गोष्ठ्याम् अस्यां प्रथम प्रबन्धम् उपस्थापितवद्भ्यः डॉक्टर गुरुराजाचार्य कल्कूर महाभागेभ्यः धन्यवादान् समर्पयामि। तथा कार्यक्रमे अस्मिन् वेदापौरुषेयत्वविचारे द्वितीयं प्रबन्धं प्रस्तुतवद्भ्यः डॉक्टर धनंजय राव महाभागेभ्यः पूर्णप्रज्ञा संशोधन मंदिर द्वारा तथा ICPR द्वारा कार्तज्ञं समर्पयामि। तथा कार्यक्रमे अस्मिन् भागग्रहीतृभ्यः सर्वेभ्यः विद्वत्कल्लजेभ्यः सादरं
वंदनानि समर्प्य वाग्व्यापारात् विरमामि। ओम स्वस्ति। सर्वेभ्यः धन्यवादाः। भवताम् आगमनेन भवताम् आगमनेन वयं सर्वे धन्याः इति उक्त्वा कार्यक्रममिमं कृष्णे समर्पयामि। श्रीकृष्णार्पणमस्तु।